अथ पंचदशोऽध्यायः। पुरुषोत्तमयोग। ऊर्ध्वमूलमधःशाखम् अश्वत्थं प्राहुरव्ययम्। छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। अधश्चोर्ध्वो प्रसुता तस्य शाखा गुणप्रवृद्धा विषयप्रवालाः। अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धेन मनुष्यलोके। न रूपमस्य ततोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा। अश्वत्थमेनं सुविरूढमूलमसङ्गशस्त्रेण दृढेन चित्वा तत्पदं तत्परिमार्गितव्यं। यस्मिन् गता न निवर्तन्ति भूयाः तमेव चाद्यं पुरुषं प्रपद्ये। यतः प्रवृत्तिः प्रसुता पुराणे निर्माणमोहाजित्सङ्गदोषा आध्यात्मनित्या विनिवृत्तकामाः। द्वन्द्वैर्मुक्ता सुखदुःखसंज्ञैर्गच्छन्तमूढा पदमव्ययं। न तद्भासते सूर्यो न शशाङ्को न पावकाः। यद्गत्वा न निवर्तन्ते तद्धाम परमं मम। ममैवांशो जीवलोके जीवभूतः सनातनः। मनःषष्ठानि इन्द्रियाणि प्रकृतिस्थानि कर्षति। शरीरं यद्वाप्नोति यच्चाप्युत्क्रामतीश्वरः। गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात्। श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च। अधिष्ठाय मनश्चाय विषयानुपसेवते। उत्क्रामन्तं सितं वापि भुजानन् वा गुणान्वितं। विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषाः। यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं। यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त चेतसाः। यदादित्यगतं तेजो जगद्भासयतेऽखिलं। यच्चन्द्रमसि यच्चाग्नो तत्तेजो विद्धि मामकम्। गामाविश्य च भूतानि धारयाम्यमोजसा। पुष्णामि चौषधी सर्वा सोमो भूत्वा रसात्मकाः। अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः। प्राणापानसमायुक्तं पचाम्यन्नं चतुर्विधं। सर्वस्य चाहं हृदि सन्निविष्टो। मतस्मृतिर्ज्ञानमपोहनं च वैदेश्य सर्वैरहमेव वेद्यो। वेदान्तकृद्वेदविदेव चाहं। द्वाविमौ पुरुषो लोके क्षरश्चाक्षर एव च। क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते। उत्तमः पुरुषस्त्वन्ये परमात्मेति उदारताः। यो लोकत्रयमाविश्य बिभर्तवेश्वराः। यस्मात् क्षरमतिस्थोऽहमक्षरादपि चोत्तमः। अतोऽस्मि लोकवेदे च प्रथितः पुरुषोत्तमः। यो मामेवं सम्मूढो जानाति पुरुषोत्तमः स सर्वविद् भजति मां सर्वभावेन भारत। इति गुह्यतमं शास्त्रमिदमुक्तं मया नघम्। एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृतश्च भारत। ओं तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पंचदशोऽध्यायः। गोपालकृष्ण भगवान की जय।